ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम स्रक्वे द्रप्सस्य धमतः समस्वरन् ऋतस्य यो नासमरन्तनाभयः त्रेन्समूर्ध्नो असुरश्चक्र आरभे सत्यस्य नावः सुकृतमपि परन्न सम्यक् संयञ्चो महिषा अहेशतसिन्धो रोर्मावधिवेना अवेविपन्न मधोर्धारा आभिर्जनयन्तो अर्कमित्प्रियामिन्द्रस्य तन्वमविवृधन् पवित्रवन्तः परिवाचमासते पितेषां प्रत्नो अभिरक्षति व्रतं महस्समुद्रं वरुणस्थिरो दधे धीरा इच्छे एकुर्धरुणेष्वारभं सहस्रधारे वते समस्वरन् दिवो नाके मधुजिह्वा असश्चताः अस्य स्पशो न निमिषन्ति भूर्णयः पदे पदे पाशिनः सन्ति सेतवः पितुर्मातुरध्याये समस्वरन् ऋचा शोचन्तः सन्दहन्तो अव्रतान् इन्द्रद्विष्टामपधमन्ति मायया त्वचमसिक्नीं भूमनो दिवस्परे प्रत्नान्मानादध्यायेत् समस्वरन् श्लोकयन्त्रासोरभसस्य मन्तवः अपानक्षासो अवधिरा अहासतरतस्य पन्थान्न तरन्ति दुष्कृताः सहस्रधारे वितते पवित्र आवाचं पुनन्ति कवयो मनीषिणाः रुद्रास एषामिशिरासो अद्रुहस्पशस्वञ्चः सुदृशो नृचक्षसः ऋतस्य गोपानदभा आय सुक्रतुस्त्रेष पवित्रा आहृद्या अन्तरा दधे विद्वान् स विश्वा भुवनाभिपश्यत्यवाजुष्टान् विद्यति कर्ते व्रतान् ऋतस्य तन्तुर्विततः पवित्र आजिह्वाया अग्रे वरुणस्य मायया धीरा आश्चित्तत्समिनक्षन्त आशतात्रा आकर्तमवपदात्यप्रभुः। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम।